Ram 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 Krishna Krishna Ram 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 Krishna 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 Ram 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 Krishna Ram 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 Krishna Ram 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 Krishna Krishna Ram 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 Krishna Ram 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 Krishna Krishna Ram Leave. Ram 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 Krishna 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 Ram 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 Hare Krishna, requesting all the devotees, all the reciters, sloka reciters, to prefix your name with the chapter number so that I can locate you. It will be easy for me to locate. Uh, and please raise your hand also. Only the reciters, please raise your hands.
Hare Krishna, dear devotees. I welcome all of you on behalf of ISKCON Mangaluru to this Shloka recitation program. On this auspicious day of Ekadashi, we are going to recite the entire 700 shlokas, which directly came from Lord's lotus mouth. It's very auspicious to recite 700 shlokas on Ekadashi day with the association of devotees. I would request all the devotees, please stay muted and follow the reciter. At the end of the each chapter, all of us will recite, chant Hare Krishna Mahamantra twice and continue to the next chapter. So now let us start with the prayer. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Ajnanatimirandasya Jnananjanashalakaya Chakshurvunmilitam Yena Tasmai Shri Gurave Namaha Shri Chaitanya Manobhishtam Sthapitam Yena Bhutale Swayam Rupaha Kada Mahyam Dadati Swapadantikam Vandeham Shri Guruho Shri Yuta Padakamalam Shri Gurun Vaishnavamscha Shri Rupam Sagrajatam Sahagana Raghunathanvitam Tam Sajivam Sadvaitam Savadhutam Parijana Sahitam Krishna Chaitanya Devam Shri Radha Krishna Padan Sahagana Lalita Shri Vishakhanvitamscha Nama Om Vishnu Padaya Krishna Prestaya Bhutale Shrimati Bhakti Vedanta Swamin iti namine Namaste Saraswati Devi Gauravani Pracharine Nirvishesha Shunyavadi Paschatya Deshatarine Vancha Kalpatarubhyascha Kripa Sindhubhya eva cha Patitanam Pavanebhyo Vaishnavebhyo Namo Namaha Namo Mahavadanyaya Krishna Prema Pradayate Krishnaya Krishna Chaitanya Namni Gauratvishe Namaha He Krishna Karuna Sindhu Dinabandhu Jagatpate Gopesha Gopika Kanta Radha Kanta Namostute Tapta Kanchana Gaurangi Radhe Vrindavaneshwari Vrishabhanusute Devi Pranamami Hari Priye Jai Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadhara Shri Vasadi Gaura Bhakta Vrinda Hare Krishna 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 Hare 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 Rama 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 Hare Hare. Let us recite Gita Mahatmya. Benefits of reading Gita. Gita Mahatmya was composed by Sri Sripad Shankaracharya. अथ गीता महात्म्या गीता शास्त्रम् इदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णुपदम् अवाप्नोति भयशोकादिवर्जितः. If one properly follows the instructions of Bhagavad Gita, one can be freed from all the miseries and anxieties of life. One will be freed from all fears in this life, and one's next life will be spiritual. Gita dhyayana shilasya pranayama parasya cha naiva santi hi papani purva janma kritani cha. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord,
The reactions of his past misdeeds will not act upon him. Maline mochanam pumsam jalasnanam dine dine sakrit geetamrita snanam samsara malanashanam. One may cleanse himself daily by taking a bath in water, but if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita Sugita Kartavya Kim Anne Shastra Vistare Ya Swayam Padmanabhasya Mukha Padmadvinisrita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures, but this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literatures, and especially because it is spoken by the Supreme Personality of Godhead. भारतामृता सर्वस्वं विष्णुर्वक्त्राद्विनीसृतं गीता गङ्गोदकं पीत्वा पुनर्जन्मा न विद्यते. One who drinks the water of the Ganges attains salvation. So, what to speak of one who drinks the nectar of Bhagavad Gita? Bhagavad Gita is the essential nectar of the Mahabharata, and it is spoken by Lord Krishna himself. सर्वोपनिषदो गावो दुग्धा गोपालनन्दना पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महा. This Gita Upanishad, Bhagavad Gita, the essence of all the Upanishads, is just like a cow, and Lord Krishna, who is famous as a cowherd boy, is milking this cow. Arjuna is just like a calf, and learned scholars and pure devotees are to drink the nectarian milk of Bhagavad Gita. Ekam Shastram Devaki Putra Geetam Eko Devo Devaki Putra Eva Eko Mantrastasya Namani Yani Karma Pekam Tasya Devasya Seva. Let there be one scripture only, one common scripture for the whole world, Bhagavad Gita. Let there be one God for the whole world, Sri Krishna. Let there be only one hymn, one mantra, one prayer, the chanting of his name. Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Rama Rama, Hare Hare. Let there be one work only, the service of the Supreme Personality of Godhead. Hare Krishna. Hare Krishna. Supriya Mataji, you can start sharing the screen. Yes, from chapter 1. Yes, Hare Krishna, Sujata BN Mataji. Please unmute and start chapter 1. Hare Om Shri Krishna Parabrahmane Namaha Atha Pratamodhyayaha Arjuna Vishada Yoga Dhritarashtra Uvacha Dharmakshetre Kurukshetre Samavetayuyutsavaha Mamakaha Pandavastaiva Kimakurvata Sanjaya Sanjaya Uvacha दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यम् उपसङ्गम्य राजा वचनमब्रवीत्
पश्यैतां पाण्डुपुत्राणाम् आचार्या महतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वास भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः पृष्ठकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिबोधश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तान्निबोधा द्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि। भवान् भीष्मश्च कर्णश्च कृपश्च समितिं जयः अश्वत्थामा विकर्णश्च सौम्यदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्काश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषामणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् अतः व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये कथं स्थापयमेच्युत यावदेतान् निरीक्षेऽहं योद्धुकानमानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रापश्यत् स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भातॄन् पुत्रान् पौत्रान् सखीं तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे
रोमहर्षश्च जायते गाण्डीवं त्रंसते हस्तात् त्वत्तेवा परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो अनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगाः सुखानि च न इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्रास्तथैव च पितामहाः मातुलाः श्वशुराः पौत्राशालाः सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु महि कृते निहत्य धर्तराष्ट्रान्नः का प्रीतिः स्याज्जनार्दन पापमेवाश्रये तस्मान् हत्वैतानाततायिनाः तस्मान् अर्हा वयं हन्तुं धार्तराष्ट्रान् सबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येते न पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं नाज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः संकरो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवति इति अनुशुश्रूम अहो बदा महत्पापं कर्तुं व्यवस्थिता वयं यद्राज्य सुखलोभेन हन्तुं स्वजनमुद्यताः यदि मां प्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे अन्त्युः तन्मे हेमतरं भवेत् संजय उवाच एवमुक्त्वा अर्जुनः सङ्ख्ये रथोपस्तवुपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। हरि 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 Hare Hare Krishna, Hare Krishna, Hare Krishna, Hare Hare Krishna, Hare, Hare Ram, Hare Ram, Hare Hare Rama, Krishna, Hare Hare Krishna, Rama, Hare Rama, Rama Rama, Hare Hare. Hare Ram, Hare Ram, Ram Ram, Hare Rama, Hare Rama, Rama Rama, Hare Hare Ram, Hare. Ram Ram, Hare R is this one, Bhavin, R. L is this one, okay? R and L, huh? Yes, Meena Gopinath. Can you please unmute? ॐ नमो भगवते वासुदेवाय अथ द्वितीयोऽध्यायः साङ्ख्ययोग तं तथा कृपयाविष्टुम् अश्रुपूर्णाकुलेक्षणं विषीदन्तम् इदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच
कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टुम् अस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यमास्मागमः पार्थ नैतत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तपः कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्ह वरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामस्तेव स्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यानिश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नं रुद्धं राज्यं सुराणामपि चाधिपत्यम् एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तपः नायोत्स्य इति गोविन्द मुक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः अशोच्यानन्वशोष्टस्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ति धीरस्तत्र न मोह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः आगमापायिनो नित्या तां स्थितिक्षस्व भारत यं हि न वृतयेन्त्येते पुरुषं पुरुषशभा समदुःख सुखं धीरं सो अमृतात्वाय कल्पते नासतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्ट्वोऽन्त्वस्था नयोस्त्वत्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वम् इदं तथं विनाशम् अव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यसोक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युद्धस्म भारत न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वन भूयः अजो नित्य शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं ययेन मजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि
यन्यानि संयाति नवानि देहे नैनं बिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो अशोष्य एव च नित्यः सर्वगतस्थाणुर् अचलोऽयं सनातनः अव्यक्त्योऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्यैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याधियुद्धा श्रेयोन् अन्यत् क्षत्रियस्य न विद्यते यादृच्छया चोपपन्नं स्वर्गं द्वारम् अपपावृतां सुखिन क्षत्रिया पार्था लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मकीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् संभावितस्य च कीर्तिं मरणादतिरिच्यते भयाद्राणदुपारतं मंसन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तव सामर्थ्यं ततो दुःखतरं नु किम् Yes, Pramod Pandit Prabhuji, unmute ಮಾಡಿ ಸ್ಟಾರ್ಟ್ ಮಾಡಿ ಪ್ರಭುಜಿ. हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महिं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते भीता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहा विक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाकायनन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्य विपश्चितः वेदवादरथा पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपराः जन्म कर्म फलप्रदां
क्रियाविशेष बहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते। त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते संगोऽस्त्वकर्मणि योगस्थ कुरु कर्माणि संगं त्यक्त्वा धनंजय सिद्ध्य सिद्ध्यो समो भूत्वा समत्वं योग उच्यते। दूरेण ह्यवरं कर्म बुद्धियोगात् धनंजय बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ताः पदं गच्छन्त्यनामयम्। यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किं प्रभाषेत किमासीत व्रजेत किम्। श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः संगस्तेषुपजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषविमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवैषैर्विधेयात्मा प्रसादमधिगच्छति।
प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणमचल प्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् यः सर्वान् पुमान् चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्म निर्वाणमृच्छति ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्य योगो नाम द्वितीयोऽध्यायः। हरे हरे कृष्णा हरे कृष्णा हरे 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 कृष्णा हरे कृष्णा कृष्ण हरे कृष्ण हरे राम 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 कृष्णा राम हरे राम हरे राम हरे राम Yes, Vaishnavi, please unmute. यस हरे कृष्ण माताजी Hare ओम श्री परमात्मने नमः अथ तृतीयोऽध्यायः कर्मयोगः अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत् किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातुतिष्ठत्य कर्मकृत कार्यदेह्यवशः कर्म समग्रं प्रविलीयते सर्व प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस्य उच्यते यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तस्य विशिष्यते नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सः यज्ञः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रशविष्यद्वम् एषवोष्टिस्वकामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यत इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः
तेजत्तानप्रदायेभ्यः यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाश्रिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः ते त्वगं भुञ्जते ते त्वगं पापाः ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः कर्म कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अगायुरिन्द्रियारामः मूगं पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते एव तस्य कृतेनार्थः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि ह्यहं न वर्तेय जातु कर्मण्यतन्दितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः उच्चीदेयुर्मे लोकाः न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि मः प्रजाः सक्ताः कर्मण्य विद्वांसः यत् कुर्वन्ति भारत कुर्याद्विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृते गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युज्यस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितो तयोर्नवशमगच्छेत् तौ ह्यस्य परिपन्थिनो श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनिष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वाष्णेय बलाद्वनियोजितः श्रीभगवानुवाच कामयेष क्रोधयेषः रजोगुणसमुद्भवः महाशनो महापाप्मा विद्यानमिह वैरिणं धूमेन व्रियते वह्निः यथादर्शो नलेन च यतोल्बेनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण नलेन च इन्द्रियाणि मनो बुद्धिः
अष्टादष्टानमुच्यते एतैर्विमोहयत्येषः ज्ञानमावृत्य देहिनं तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परस्तस्तु सः एवं बुद्धेः परं भूत्वा संस्तभ्यात्मनमात्मनः एहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरे कृष्णा हरे कृष्णा कृष्ण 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 हरे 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 राम हरे राम कृष्ण कृष्ण हरे हरे राम राम कृष्ण हरे हरे कृष्ण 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 हरे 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 राम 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 हरे। Manisha, Hare Krishna. Can you please unmute? Can you please on your video? Yes. Yes. Okay. We can start, Mataji. Yes, yes, yes. Shri Krishna Chaitanya Prabhu Nityananda Shri Advait Gadadhar Shivasadi Gaura Bhaktavinda. Hare Krishna, you can directly start. No need to say anything. Directly go to the chapter, okay? We did all Mangalacharan at the beginning. So Om Namo Bhagavate Vasudeva is also not required. Directly you can start the shloka. Okay. Requesting all the reciters to directly start. Yes. Okay. Shri Bhagavan Uvacha Imam Vivasvati Yogam Proktavanahamavyayam Vivaswan Manave Praha Manurikshva Kavi Bravi Evam Parampara Praptam Imam Rajarshayo Vidu Sakale Neha Mahata Yogo Nashta Parantapa Saivayam Maya Tedya Yoga Prokta Puratana Bhaktosi me sakha cheti rahasyam yeduta mama Arjuna uvacha aparam bhavato janma param janma vivasvata kathameda vijaniyam tvamadau praptavan iti Shri Bhagavan uvacha बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यं मेवं यो वेत्ति तत्पथा त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वितरागभयक्रोधा मन्मया मामुपाश्रिता बहवो ज्ञानतपसा पूतमद्भावमागता येथा मामप्रद्यन्ते तं तथैव भजाम्यहं मम वर्त्मानुवर्त्मन्ते मनुष्या पाथ सर्वशा वंशन्तः कर्मणां सिद्धिं यजन्ता इह देवता क्षिपं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया शिष्टं गुणकर्मं विभागश
तस्य कर्तारमपि मां विद्य कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बाध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरुर्कर्मेव तस्मात् त्वं पूर्वे पूर्वतरं कृतं किं कर्म किम् अकर्मेति कवप्योऽप्यत्र मोहिता तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोद्धव्यं च विकर्मणा अकर्मणश्च बोद्धव्यं गहना कर्मणो गति कर्मण्यकर्म यः पश्येत् अकर्माणि च कर्मय स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत् यत् स सर्वे समारम्भा कामसङ्कल्पवर्जिता ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधा त्यक्त्वा कर्मकलासङ्गं नित्यतृप्तो निराशया कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति स निराशीयत चित्तात्मा त्यक्ता सर्वपरिग्रह शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यत्र च लाभसन्तुष्टो द्वन्द्वातीतो विमत्सर समसिद्धाव असिद्धौ च कृत्वापि न निबध्यते गतासङ्गश्च मुक्तस्य ज्ञानवस्थितचेतस यज्ञायाचरता कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महवि ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञं योगिना परुपासते ब्रह्माग्नौ अपरे यज्ञं यज्ञेनैव पजुवति श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयान्यन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपोयज्ञ योगयज्ञास्तथा परे स्वाध्याय ज्ञानयज्ञाश्च यतय संशिता व्रता अपाने जुह्यवति प्राणं प्राणे प्राणं तथा परे प्राणापान गतिरुद्ध्वा प्राणायापरयानः अपरिनियततारः प्राणेषु जुह्वति सर्वेप्येते यज्ञविदो यज्ञक्षपितकल्मष यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकोऽस्य यज्ञस्य कुतोऽन्य कुरु सत्तम एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मणान् विद्धि धर्मान् ज्ञाता विमोक्षसे श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानायज्ञ परन्तप सर्वकर्मखिलं पार्थ ज्ञाने परिसमाप्यते
तद्विद्धि प्राणिपानेतं परिप्रश्नेन सेवया उपदेक्षान्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनां यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषानि द्रक्षसास्मज्ञवोऽस्मि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमं सर्वं ज्ञानाल्पत्वेनैव वृजिनं सन्तिरिष्यसि यथैधांसि समिद्धोगिर्भस्मसात् कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मानि विन्दति श्रद्धावान् लभते ज्ञानं ततः परसंयतेन्द्रिय ज्ञानं लब्ध्वा परं शान्तिम् अचिरेणाधिगच्छति अज्ञाश्च श्रद्धानाश्च संयशात्मात् विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसंशयकर्माणां ज्ञानसञ्चिन्न संशयाम् आत्मवन्तं न कर्माणि निबध्नान्ति धनञ्जय तस्माद् अज्ञानसम्भूतं हृत्सं ज्ञानासीनात्मना चित्वं संशयं योगम् आतिष्ठोत्तिष्ठ भारत। ॐ तत्सदिति श्रीभगवद्गीतासु उपनिषत्सु विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानकर्म संन्यास योग नाम चतुर्थाध्यायः। हरे कृष्ण हरे हरे कृष्ण हरे कृष्ण राम राम हरे हरे। Yes, Jayalakshmi Mataji, please unmute. हरे कृष्ण। Yes, Hare Krishna. अथ पंचमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेयायेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्म सन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगौ पृथक् बाला प्रवदन्ति न पण्डिताः एकमाप्यस्थितः सम्यक् उभयोर्विन्दते फलम्। यत्साङ्ख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः
लिप्यते न स पापेन पद्मपत्रामिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यास्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफल संयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्या पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडिता समदर्शिनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद्ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्म निर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्म निर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैधायत आत्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्म निर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकामहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण Hare Krishna, राम हरे हरे Hare हरे कृष्ण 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 हरे हरे Krishna, Hare Krishna, कृष्ण Krishna हरे राम Hare Hare. Hare Hare. Yes, Vanishri, please unmute. हरे कृष्ण। Hare Krishna. अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवान् उवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तद्योच्यते उद्धरेदात्मनात्मानं नात्मानमवसादयेत्
आत्मैव आत्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मत्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्वैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मसमाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समालोष्ट्राश्मकाञ्चनः सुहृन्मित्रार्युदासीना मध्यस्थद्वेष्य बन्धुषु साधुष्टपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी यतचित्तात्मा निराशीरपरिग्रह शुचौ देशे प्रतिष्ठाप्य स्थिरमानसमात्मनः नात्युचितं नातिनीचं चैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये समं कायशिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मविगतभिः ब्रह्मचारीरते स्थितः मनः संयम्य मच्चित्तो युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत् संस्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृह सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःख संयोगः वियोगं योगसंज्ञितम् स निश्चयेन योक्तव्यो योगो निर्भिन्नचेतसा संकल्प प्रभवान् कामान् त्यक्त्वा सर्वानशेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियमैतत् आत्मन्येव वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन् एवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी महि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि बलवद्दृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवान् उवाच
असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयतिः श्रद्धयोपेतो योगाश्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाभावो विमूढो ब्रह्मणः पति एतन्मे संशयं कृष्ण चेतुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य चेता न ह्युपपद्यते श्रीभगवान् उवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वतीः समाः शुचीनां श्रीमतां गेहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदैहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धकल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयम योगो नाम षष्ठोऽध्यायः। हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण हरे राम राम राम। ಎಸ್ ಲೀಲಾ ದೇಸಾಯಿ ಅವರೇ ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ. ಅನ್ಮ್ಯೂಟ್ ಆಗಿಲ್ಲ, ನೀವು ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ. ಅನ್ಮ್ಯೂಟ್ ಆಗಿದ್ದೀನಿ. ಹರೇ ಕೃಷ್ಣ ಮಾತಾಜಿ. ಓಂ ಶ್ರೀ ಕೃಷ್ಣ ಪರಬ್ರಹ್ಮಣೇ ನಮಃ. ಅಥ ಸಪ್ತಮೋಧ್ಯಾಯಃ ಜ್ಞಾನ ವಿಜ್ಞಾನ ಯೋಗಃ. ಶ್ರೀ ಭಗವಾನುವಾಚ ಅನ್ಮ್ಯೂಟ್ ಮಾಡ್ಕೊಳ್ಳಿ ಮಾ, ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ, ಮ್ಯೂಟ್ ಅಲ್ಲಿ ಇದ್ದೀರಿ. ಒಂದ್ ನಿಮಿಷ. ಈಗ ನೋಡಿ, ಈಗ ಟ್ರೈ ಮಾಡಿ. ಆಯ್ತು. ಓಂ ಶ್ರೀ ಕೃಷ್ಣ ಪರಬ್ರಹ್ಮಣೇ ನಮಃ. ಅಥ ಸಪ್ತಮೋಧ್ಯಾಯಃ ಜ್ಞಾನ ವಿಜ್ಞಾನ ಯೋಗಃ. ಶ್ರೀ ಭಗವಾನ್ ಉವಾಚ ಮಯ್ಯಾ ಶಕ್ತ ಮನಃ ಪಾರ್ಥ ಯೋಗಂ ಯುಜ್ಯನ್ಮದಾಶ್ರಯಃ ಅಸಂಶಯಂ ಸಮಗ್ರಂ ಮಾಂ ಯಥಾ ಜ್ಞಾತಸಿ ತಚ್ಚುಣುಃ ಜ್ಞಾನಂ ತೇಹಂ ಸವಿಜ್ಞಾನಂ ಇದಂ ವಕ್ಷ್ಯಾಮ್ಯಶೇಷತಃ ಯಜ್ಞಾತ್ವಾ ನೇಹ ಭೂಯೋನ್ಯತಃ ಜ್ಞಾತವ್ಯಮವಶಿಷ್ಯತೆ ಮನುಷ್ಯಾಣಾಂ ಸಹಸ್ರೇಷು ಕಶ್ಚಿದತಿ ಸಿದ್ಧಯೇ ಯುತತಾಮಾಪಿ ಸಿದ್ಧಾನಾಂ ಕಶ್ಚಿನ್ ಮಾ ವೇತ್ತಿ ತತ್ವತಃ ಭೂಮಿರಲಾಪನಲೋ ವಾಯು ಖಂ ಮನೋ ಬುದ್ಧಿರೇವ ಚ ಅಹಂಕಾರ ಇತಿ ಯಮ್ಮೆ ಭಿನ್ನಾ ಪ್ರಕೃತಿರಿಷ್ಟದಃ ಅಪರಯಾಮಿತ್ವಸ್ವಾನಾಂ ಪ್ರಕೃತಿ ವಿದ್ಯಮೆ ಪರಾಂ ಜೀವಭೂತ ಮಹಾಭಾವೋ ಏದಂ ಧಾರ್ಯತೆ ಜಗತ್ ಏತದ್ದೋ ನೀನಾನಿ ಭೂತಾನಿ ಸರ್ವಾಣ್ಯತ್ತು ಪರಾದಯಃ ಅಹಂ ಕೃತ್ನಸ್ಯ ಜಗತಃ ಪ್ರಭವ ಪ್ರಳಯಸ್ತತಾ ಮತ್ತ ಪರತರಂ ನಾನ್ಯತಃ ಕಿಂಚಿದಸ್ತಿ ಧನಂಜಯ ಮಯಿ ಸರ್ವಮಿದಂ ಪ್ರೋತಂ ಸೂತ್ರೇ ಮಣಿಗಣ ಇವ ರಸೋಹಮಪ್ಸು ಕೌಂತೆಯ ಪ್ರಭಾಸ್ಮಿ ಶಶಿಸೂರ್ಯಯೋಃ ಪ್ರಣವ ಸರ್ವ ವೇದೇಷು ಶಬ್ದಕೆ ಪೌರುಷ ಋಷುಃ ಪುಣ್ಯೋ ಗಂಧ ಪೃಥುಮ್ಯಾಂಚ ತೇಜಸ್ಮ್ಯಾಸ್ಮಿ ವಿಭೋ ವಸೋ ಜೀವನಂ ಸರ್ವಭೂತೇಷು ತಪಸ್ಯಾಸ್ಮಿ ತಪಸ್ವಿಷು ಬೀಜಂ ಮಾ ಸರ್ವಭೂತಾನಾಂ ವಿದ್ಧಿ ಪಾರ್ಥ ಸನಾತನಂ ಬುದ್ಧಿರ್ಬುದ್ಧಿಮತಾಮಸ್ಮಿ ತೇಜಸ್ವಿನಾಮ್ಯಹಂ
ಸ್ವಲ್ಪ ಸ್ಲೋ ಓದಿ ಓಕೆನಾ. ಸ್ಲೋ ಓದ್ಬೇಕಂತ ಹೇಳ್ತಾ ಇದಾರೆ ಇಲ್ಲಿ, ಅವರಿಗೆ ಫಾಲೋ ಮಾಡಕ್ಕಾಗಲ್ಲ ಅದಕ್ಕೆ. ಎಸ್ ಓಕೆ. ಬಲಂ ಬಲವತಾಂ ಚಾಹಂ ಕಾಮರಾಗ ವಿವರ್ಜಿತಂ ಧರ್ಮ ವಿರುದ್ಧೋ ಭೂತೇಷು ಕಾಮೋಸ್ಮಿ ಭರತರ್ಷಭಃ ಏವ ಚೈವ ಸಾತ್ವಿಕಾ ಭಾವ ರಾಜಸಾಸ್ತಾಮಸಾಶ್ಚಯೇ ಮತ್ತ ಏವೇತಿ ತಾನ್ ವಿದ್ಧಿ ನಃ ತ್ವಂ ತೇಷು ತೇ ಮಯಿ ತ್ರಿವಿಗುಣರ್ಮಯಿರ್ಭಾವೈ ರೇಭಿ ಸರ್ವಮಿದಂ ಜಗತ್ ಮೋಹಿತಂ ನಾಭಿಜಾನಾತಿ ಮಾಭ್ಯೆ ಪರಮವ್ಯಯಂ दैवी हेषा गुणमयी ममा मया दुरत्यय मामेव ये प्रपद्यन्ते मायामेतां तरन्ते ते न मां दुष्कृत न मूढो प्रपद्यन्ते नराधमा मया या प्रहृतज्ञानान असुरं भावमाश्रितः चतुर्विधा भजन्ति मां जना सुकृतोऽर्जुनः आर्तो जिज्ञासुरार्ति ज्ञानी च भरतर्षभः तेषां ज्ञानी नित्ययुक्तः एक भक्तिर्विशशिष्यते प्रिय हि ज्ञानिनोतर्थम् अहं स च मम प्रिय उदार सर्व एवैते ज्ञानी तात्मैव मे प्रतम् अस्ति स हि युक्तात्मा मामेवानुत्तमगतिं बहूनां जन्मनामन्ते ज्ञानवान् माप प्रपद्यन्ते वासुदेव सर्वमिति स महात्मा सुदुर्लभः कामस्तैर्यज्ञान प्रपद्यन्तेऽन्य देवतः तं तं नियममास्ताय प्रकृत्या नियतस्वः यो यो यां यां तनुभक्तः श्रद्धयार्चितुमिच्छति तस्य तस्य चलां श्रद्धां तामेव विदद्याम्यहं स तया श्रद्धया युक्तः तस्याराधनमीहते लभते च तात् कामान् मय्येव विहितान्तहीन् अव अन्तो वत्तु फलं तेषां तद्वत्सलप्मी मेधसां देवान् देवयजतो यान्ति मद्भक्ता यान्ति मापपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामुबुद्धयः परं भावमजानन्तो मम व्ययः मनुत्तमं नाहं प्रकाश सर्वस्य योगमाया समावृता मूढोऽयं नाभिजानाति लोको मामजवैयहं वेदाहं समतीतानि वर्तमानि चार्जुनः भविष्याणाचि भूतानि मां तु वेद न कश्चनः इत्पद्वेषु समुत्तेन द्वन्द्वमोहेन भारतः सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तपः येषां तन्त्वगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ति मा दृढव्रता जरा मरण मोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म त्वधिकृत्स्थम् अध्यात्म कर्म चाखिलम् साधिभूताधिदैवं मां साधि यज्ञं च ये विदु प्रयाण काले पिचि पापं ते विदुर्युक्ति चेतसः ओम तत्सति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे कृष्णार्जुन संवादे ज्ञान विज्ञान योगो नामः सप्तमोऽध्यायः। हरे कृष्ण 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 हरे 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 राम हरे राम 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 कृष्ण हरे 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 राम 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 हरे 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 कृष्ण कृष्ण हरे राम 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 हरे राम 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 हरे हरे कृष्ण हरे Yes, Uma Devi, yes, Narayan, please unmute. And yes, can you please unmute? Yes, you can start. हरे कृष्ण माताजी। अथाष्टमोऽध्यायः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञ कथं गोत्र देहेऽस्मिन् मधुसूदन
प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवत्करो विसर्गः कर्म संज्ञित अधिभूतं क्षरो भाव पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतं वर अन्तकाले च मामेव स्मरन् मुक्त्वा कळेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं व्यापिस्मरन् भावं त्यजत्यन्तकळेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यर्पितमनो बुद्धिर्मामे वेश्यसि संशयः अभ्यासयोगयुक्तेन चेतसान्यगामिना परमं पुरुषं दिव्यं यदि पार्थानुचिन्तयन् कविं पुराणमनुशासितारम् अणोरणीयं समनुस्मरेद्य सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यत्तयो वीतदागा यद् Hare Krishna. You can switch off your mute. मूर्ध्यादायात्मनः प्राणम् आस्थितो योगधारणम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयादित्यजन् देहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवनल्लोका पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तं तेहोरात्रविदो जना अव्यक्ताद्व्यक्तयः सर्वा प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैव व्यक्तसंज्ञके भूतग्रामस्य एवायं भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यहरागमे परस्तस्मात् तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यस सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्तमाहु परमं गतिं यं प्राप्य निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततम् यत्र काले त्वनावृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभा अग्निर्ज्योतिरः शुक्ल षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्ण षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गतिह्येते
जगतः शाश्वते मते यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते स्मृति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् फलं प्रतिष्ठम् तत् सर्वमिदं ಸುಪ್ರಿಯಾ ಸ್ಕ್ರಾಲ್ ಡೌನ್ ಮಾಡಿ ಸ್ವಲ್ಪ. ಓಕೆ. योगी यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपेति चाद्यम्. ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर ब्रह्म योगो नाम अष्टमोऽध्यायः. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम हरे राम राम हरे हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे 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 कृष्ण राम हरे कृष्ण हरे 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 Thank you. हरे कृष्ण कृष्ण हरे हरे. Yes, Priya Kamath, can you please unmute? ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ नवमोऽध्यायः. श्री भगवान् उवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमम् प्रत्यक्षावगमन् धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धधानाः पुरुषा धर्मस्यास्य परन्तप अप्राप्यमान्निवर्तन्ते मृत्यु संसारवर्त्मनि मया तत्मिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहन्तेष्वव्यवस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितौ नित्यं वायु सर्वत्र गो महान् यत्तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम् मोगाशामोघकर्माणो मोगज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम्
सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञस्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतं पिताहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोङ्कार रुक्साम यजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासशरणं सुरत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यहमहं वर्षन् निगृणामृत्सुजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुनम् त्रैविद्या मां सोमपा पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनु प्रपन्ना गता गतं काम कामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेन तश्च ते यान्ति देवव्रता देवान् पितॄन्यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपर्युतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थ व्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्रास्तेऽपि यान्ति परां गतिं किं पुनर्ब्राह्मणः पुण्या भक्ता राजर्षयस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मध्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्य योगो नाम नवमोऽध्यायः।
Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Hare Rama, Rama, Hare Rama Rama. Rama, Hare Hare Hare. Krishna, Hare Krishna, Krishna Hare Ram, Hare Ram, Ram Ram, Hare Hare. Hare Rama, Rama Rama, Hare Ram Hare. Ram Ram, Hare Hare. Hare Krishna. Sumalata, please unmute. Can you please on your video? Yeah, you can start. Hare Krishna. Hare Krishna. हरे कृष्ण। अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवान् उवाच भूय एव महाबाहो शृणु मे परमां वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। Hare Krishna, slow, slow, slow. Because others have to follow with you, right? Okay. And with the tune, if you can recite, that would be nice. Name. Not reading, okay. It should be with the little tune. Okay. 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 न मे विदुःसुरगणा प्रभवं न महर्षयः अहमादिः देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोह क्षमसत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च अहिं Yes. Oh, her connection lost. Yes, anyone would like to recite 10th chapter? Her connection is lost. Who can recite well can message me. I'm going to unmute them. Yeah, she joined. Yes, yes, Sumalata. Can you, Hare Krishna? Can you unmute? Can you please unmute, Sumalata? Yeah. Can you hear me, Mataji? Now we can hear you. Yes. Now can you? Yes, yes. Continue, continue. Maharshaya. Please slow, chant slowly. Maharshaya saptapurve महर्षया सप्तपूर्वे चत्वारो मनवस्ततः मद्भावा मानसच्चाता येषां लोक इमां प्रजः एतां विभूतिं योगं च मम यो वेति तत्त्वतः सोऽविकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावा समन्वितः मच्चित्ता मद्गतप्राणा बोधयान्त परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयाम्यात्म भावस्तो ज्ञानदीपेन भास्वतः अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्ततः असीतो देवलो व्यास स्वयं चैव ब्रवीषि मे सर्वमेतद्ऋतं मन्ये यन्मां वदसि केशव न हि ते भगवान् व्यक्तिं विदुर्देव न दानवा स्वयमेवात्मनात्मानां वेतत्वं पुरुषोत्तमा भूतभावन भूतेशा देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्यह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां स्वां व्याप ನಾನು again her connection is lost. Yes, please unmute.
Sorry, Mataji. Continue, please. Okay. वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां स्वां व्याप्य तिष्ठसि कथां विद्यामहं योगिं स्वां सदा परिचिन्तयान् केषु केषु च भावेषु चिन्त्योऽसि भगवान् मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कर्तय्य तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्तते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुर्ज्योतिषां रविरांशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहं पुरोदशं च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दा सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्येमक अक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्छैश्रवसमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपाम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पा सर्पानामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादशम् अहं पितॄणामर्यमश्चास्मि यमसंयमतामहं प्रह्लादश्चास्मि दैत्यानां कालकलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनपवतामस्मि रामशस्त्रबृहत् अहं जशानामकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यां चैवाहमर्जुन अध्यात्मविद्यानां वादप्रवदतामहम् अक्षराणाम् अकारोऽस्मि द्वन्द्वसामासिकस्य च अहमेवाक्षयः कालो दाताहं विश्वतोमुखः मृत्युसर्वाहरश्चाहम् उद्भवश्च भविष्यतां कीर्तिश्रेर्वाक्च नारीणां स्मृतिर्मेधा धृतिक्षमा मृतः साम ततः साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वां सत्त्ववतामहं ऋषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यास कवीनामूषणा कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्छापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत्स्यान् मया भूतान् चराचरं मन्तोऽस्ति मम दिव्यानां विभूतीनां परन्तपः एष तुद्देशतः प्रोक्तो विभूतेर्विस्तरो मयः यद्यद्विभूतिमत्सत्त्वां श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंश संभवाम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विस्तभ्याहम् इदं कृत्स्नम् एकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे
श्रीकृष्णार्जुन संवादे विभूति योगो नाम दशमोऽध्यायः। हरे Hare Krishna, Krishna Krishna, Hare Hare, Rama Hare Rama Hare Hare, हरे राम हरे Hare राम Rama, Hare Rama, Rama Rama, Hare Hare, Rama Hare Ram, Hare, Hare Hare Ram, Rama, Ram Hare Ram, Rama, Hare Rama Hare, Rama, Hare Hare. Krishna. Yes, Mridula Badarish, please unmute. हरे कृष्ण। श्री परमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूप संदर्शन योगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम। भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम्। एवमेतद्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम। मन्यसे यदि तच्चक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोत्तसहस्रश नानाविधानि दिव्यानि नानावर्णाकृतीनि च। पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्चाश्चर्याणि भारत। इहैकस्तं जगत्कृत्स्नं पश्याध्यासचराचरं मम देहे गुडाकेश यच्चान्या द्रष्टुमिच्छसि। न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यथायुधम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम्। दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः। तत्रैकस्तं जगत्कृत्स्नं प्रविभक्तामनेकदा अपश्यद्देव देवस्य शरीरे पाण्डवस्तदा। ततः स विस्मयाविष्टो ऋषिरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेः सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषींश सर्वानुरगांश दिव्यान् अनेकबाहोदरवक्त्रनेत्रं पश्यामि त्वां स्वरतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप। किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तमन्तं पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तानलार्कद्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्यय शाश्वत धर्मगोप्त सनातनस्त्वं पुरुषो मतो मे। अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहों शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम्
द्यावा पृथिव्यो हृदिमन्तरं हि व्याप्तं त्वयैकेन दशश्च सर्वाः दृष्ट्वाद्भुतं रूपमिदं तवोग्रं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्गविशन्ति केचित् पीताः प्राञ्जलयो गृह्णन्ति स्वस्तित्युक्त्वा महर्षिसिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च सात्याः विश्वेश्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहुदरं बहुदंष्ट्राकरालं दृष्ट्वा लोकाः प्रव्यथितास्तथाहं नभस्पृष्टं दीप्तमनेकवर्णं व्याथाननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्धामि शमं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी चित्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्गैः भीष्मद्रोणसूत्रपुत्रस्तथासौ साहसमदीयैरपि योतमुखैः वक्त्राणि ते त्वरमाण विशन्ति दंष्ट्राकरालानि भयानकानि केचित् विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहुवोऽम्बुवेगाः समुद्रमेवाभिमुखाद्रवन्ति तथा तवामि नरलोकवीराः विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोका स्थवापि वक्त्राणि समृद्धवेगा लीलीयसे ग्रसमाण समन्तात् लोकान् समग्रान् वदनैज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं वासस्तवोग्रा प्रशपन्ति विष्णु। Hare Krishna. Yes, Kumara, Madrish, you can continue. From where she stopped? हिमेतो भवानुग्ररूपः नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षय प्रवृद्धः लोकान् समाहर्तुमिह प्रवृत्तः ऋते पित्वा न भविष्यन्ति सर्वे एव स्थिता प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्य राज्यं समृद्धं मयैवैते निहतः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया अतां त्वं जहि मा व्यधिष्ठाः युध्यस्व चेतासि रणे सपत्नान् सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटे नमस्कृत्वा भूय एव कृष्णं सगद्गदं भीतः प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्य जगत्प्रवृष्यत्यनुरज्यते च रक्षांसि वीथानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः
कस्माच्च तेन न मेरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानं वेत्थासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपा वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्व नमो नमस्तेऽस्तु सहस्रकृत्व पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादत पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामित विक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसवं युदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावः सार्थमसत्कृतोऽसि विहारशय्यासन भोजनेषु एकोतमप्यच्युत तत्समक्षं तत्क्षामये त्वामहमप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽप्यधिकः कुतोऽन्यः लोकत्रयेऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यं पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम् अदृष्टपूर्वं रुतितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाध्यं यन्मे त्वदन्येन न दृष्टपूर्वं न वेद यज्ञाध्ययनैर्न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्यहं लोके दृष्टं त्वदन्येन कुरु प्रवीर मा ते व्यथा मा च विमूढभावः दृष्ट्वा रूपं घोरमिदृङ्ममेदं रूपेतभिः प्रीतमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेवं स्मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेतः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टमानसि यन्मम देवा अप्यस्य रूप्यस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेज्जया शक्य एवं विदो द्रष्टुं दृष्टमानसि मां यथा भक्त्या त्वनन्यया शक्यः अहमेवं विदोऽर्जुन ज्ञातुं दृष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमः मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूप संदर्शन योगो नाम एकादशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण राम हरे राम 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 हरे कृष्ण हरे राम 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 हरे हरे राम हरे राम हरे राम कृष्ण हरे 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 राम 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 हरे हरे। Please Gayatri, please unmute. हरे कृष्ण माताजी। हरे कृष्ण। अथ द्वादशोऽध्यायः भक्ति सेवयोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वां पर्युपासते ये चाप्यक्षरम् अव्यक्तं तेषां के योगवित्तमः।
श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मतः ये त्वक्षरं निर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गं चिन्त्यं च कूटस्थम् अचलं ध्रुवम् सन्नियमेन्द्रियगमं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्तां मृत्यु संसारसागरात् भवामि न चिरात् पार्थ मया वेशितचेतसाम् मयैव मन आधत्स्य मयि बुद्धिं निवेशय निवसिष्यसि मयैव अत ऊर्ध्वं न संशयः अत चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामि इच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थम् अपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् त्यागश्चानिन्त अनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कार समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तसमे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगै मुक्तो यस च मे प्रियः अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यतः सर्वारं परित्यागी यो मद्भक्तसमे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान्य समे प्रियः समशत्रौ च मित्रे च तथा मानापमानयो शीतोष्ण सुख दुःखेषु समसंगविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरम् मतिर्भक्तिमान् मे प्रियो नरः ये तु धर्मामृतम् इदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्तेऽतीव मे प्रियः ओम तत्सत् इति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्याय योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्ति योगो नाम द्वादशोऽध्यायः। हरे कृष्ण माताजी। हरे कृष्णा हरे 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 राम हरे राम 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 हरे राम हरे राम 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 हरे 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 राम कृष्ण कृष्ण हरे राम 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 हरे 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 राम। Girija Menon, please unmute. Girija Menon, please unmute. You have to unmute. Yes. Start. भगवानुवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानज्ञेयं च केशव।
श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्येविधीयते एतद्देव वेत्ति यं तं प्राहुः क्षेत्रज्ञ इति दादिदः क्षेत्रज्ञं चाभिमा विद्धि सर्वक्षेत्रेषु भारत क्षेत्रज्ञस्योज्ञानं यत्तज्ज्ञानं मदं मम तत्क्षेत्रं यच्च यद्विकारे यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिर्भिर्बाहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतान्यहंकारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियं गोचरः इच्छा देश सुखं दुःखं संगादश्चेदना धृतिः एतत्क्षेत्रं समासेन सविकारमुदाहृतम् अमानितत्वमदं विद्वा महिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अहङ्कारमेव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् असक्तिरनभिष्वङ्गः पुत्रदार गृहादिषु नित्यं च समचित्तत्व विष्टानिष्टोपतिषु मये चानन्ययोगेन भक्तिरव्यभिचारिणी व्यविक्तदेशा सेवित्वं रतिर्जना संसदि अध्यात्मज्ञान नित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा मृतस्मृते अनादिमत्परं ब्रह्म न सत्तन्न सदुच्यते सर्वदा पाणिपादं तत् सर्वदोक्षिशिरोमुखं सर्वदः श्रुतिमल्लोके सर्वामृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिन्दरन्तश्च बुधुदाना मातरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्दिके च तत् अविभक्तं च भूतेषु विभक्तिमिव च स्थितं भूतभर्तृ च सज्ञेयं ग्रासिष्णु प्रभविष्णु च ज्योतिषामपि ज्योतिस्तमसा परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्टितम् इति क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्ता एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुष चैव विद्यानाब्धि उभावपि विकारांश्च गुणाश्चैव विद्धिं प्रकृतिसम्भवान् कार्यकारणकर्तृत्व हेतु प्रकृतिरुच्यते पुरुष सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थो हि मुक्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदा सद्यो निजन्मसु उपदृष्टानुमन्दा च भर्ता भोक्ता महेश्वरः परमात्मेति चाच्युक्तो देहेऽस्मिन् पुरुषः परः या एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वदा वर्तमानोऽपि न स भूयो विजायते ज्ञानेनात्मनि पश्यन्ति केचिदात्मानमात्माना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्द श्रुत्वा नेभ्य उपासते तेऽपि चादितरन्त्येव नित्यं श्रुतिपरायणाः यावत् संजायते किञ्चित् सत्त्वं तावरजङ्गमं क्षेत्रक्षेत्रज्ञ संयोगा तद्विद्धि परदर्शभा समं सर्वेषु भूतेषु तिष्ठितं परमेश्वरं विनिश्यस्व विनश्यन्तं या पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हिनस्त्यात्मनात्मानं ततो याति परां गतिम् प्रकृतैव च कर्माणि क्रियमाणानि सर्वशः या पश्यति तदात्मानः भर्तारं न स पश्यति यदा भूतपृथग्भाव एकस्तामनुपश्यति तत एव च विस्तारं
ब्रह्म संप्यजेत तदा अनादित्वा गुणात्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्य आकाशं नोऽपि लिप्यते सर्वत्रावस्थितो देहे तदात्मानो लिप्यते यदा प्रकाशयत्येकः कृष्णं लोकमिदं रविः क्षेत्रं क्षेत्री तदा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेव अन्तरज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् इति 13 अध्यायं क्षेत्रक्षेत्रज्ञ विभागपूर्वम् अध्याय समाप्तम्। हरे कृष्णा हरे कृष्णा हरे कृष्णा हरे कृष्ण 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 हरे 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 राम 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 कृष्ण कृष्ण हरे राम हरे हरे कृष्ण राम हरे कृष्ण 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 हरे हरे कृष्ण हरे हरे राम हरे राम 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 हरे हरे कृष्ण हरे हरे कृष्ण कृष्ण हरे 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 राम हरे राम राम हरे राम हरे कृष्ण कृष्ण हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम Meera राम Vyas, राम। can you please raise your hand? I am not able to find you. Meera Vyas. ಹರೇ ಕೃಷ್ಣ ಮೀರಾ ವ್ಯಾಸ್. ಸುಪ್ರಿಯ ಅವರೇ, ನಿಮ್ಗೆ ಮೀರಾ ವ್ಯಾಸ್ ಸಿಗ್ತಾ ಇದಾರ ನೋಡಿ, ನನ್ಗಂತೂ ಸಿಗ್ತಾ ಇಲ್ಲ. ಮೀರಾ ಎಸ್ ಇದ್ದಾರೆ ಮಾತಾಜಿ. ಮೀರಾ ಎಸ್ ಅಲ್ಲ, ಮೀರಾ ವ್ಯಾಸ್. ಓಕೆ. ಮೀರಾ ವ್ಯಾಸ್, ಪ್ಲೀಸ್ ರೇಸ್ ಯುವರ್ ಹ್ಯಾಂಡ್. ಇಲ್ಲ ಅವರಿಲ್ಲ. Yes, 14th chapter. ಯಾರು ಓದ್ತೀರಿ 14th chapter? Yes, who wants to read 14th chapter? Hare Krishna. One who can read. Smita, can you read, Smita Mataji? Okay, Divya Rukmini Devidasi, she wants to read, she is telling. Hare Krishna Meera Vyas, if you are there, please raise your hand. Divya Rukmini Devidasi. Yes, Hare Krishna. Hare Krishna Mataji. Hare Krishna. Chapter 14. Yes. Hare Krishna, chapter 14. Om Namo Bhagavate Vasudevaya. We have to start, Mataji, otherwise I had to give to someone else. Yeah, one second, Mataji. 2 minutes. No, 2 minutes is difficult to do. 1 second, Mataji. चतुर्दशोऽध्यायः गुणत्रयविभागयोगः श्रीभगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमिदो गतः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागत सर्गोऽभिनोपजायन्ते प्रलयेन व्यतन्ति च मम यो निर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति तासां ब्रह्म महद्योनिरहं बीजप्रदपिता सत्त्वं रजस्तम इति गुणा प्रकृति सम्भव विबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्ख्येन चानघा रजोरागात्मकम्. Bit slow, okay? Others have to follow with you.
ओके रजो रघात्मगं विद्धि तृष्णा संघसमुद्भवं तन्निबध्नादि कौन्तेय कर्म संख्येन देहिनं तस्मात् त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभे तन्निबध्नादि भारत सत्वं सुखे संचयति रजः कर्मणि भारत ज्ञानमावृत्य दुतम प्रमादे संजयत्युध रजस्तमश्चाधिभूय सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तथा विद्यात् विवृद्धं सत्वमित्युध लोभ प्रवृत्तिरारम्भ कर्मणाशम स्पृहा रजस्त्येधानि जायन्ते विवृद्धे भरदर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येधानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं यादि देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्ख्येषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुहृदस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसा भवदो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्त मध्ये तिष्ठन्ति राजसा जगन्यगुणवृत्तिस्त्वात् अधो गच्छन्ति तामसा नान्यं गुणेभ्यः कर्तारं यथा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणेदानानित्यत्रीन् देही देहसमुद्भवान् जन्म मृत्युजरा व्याधे जन्म मृत्युजरा दुःखे विमुक्तो मृदमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेदा अतीतो भवति प्रभो किमाचार कथं चैधां स्त्रीन् गुणानधिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टिः सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठन्ति नेङ्कते समदुःखसुखस्वस्थ समलोष्टाश्म काञ्चन तुल्यप्रिया प्रियो धीर तुल्यनिन्दात्म संशुधि मानापमानयो तुल्यो मित्रारिपक्षयो सर्वारम्भ परित्यागी गुणातीत स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखैसैकान्त्यकस्य च हरि ओं तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्ण हरे राम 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 हरे राम हरे हरे राम हरे राम राम कृष्ण कृष्ण हरे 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 राम राम हरे हरे कृष्ण कृष्ण हरे हरे कृष्ण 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 हरे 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 राम राम कृष्ण हरे कृष्ण Yes, Jayashri, please unmute. हरे कृष्ण माता जी। श्री कृष्ण परब्रह्मणे नमः। अथ पंचदशोऽध्यायः पुरुषोत्तम प्राप्ति योगः। श्री भगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवितो अधश्चोर्ध्वं प्रस्तुतः सस्य शाखाः गुणप्रवृद्धविषयप्रवालाः अधश्च मूल्यानुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके
न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेमं सुमिरूढमूलम् अशङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गतानि निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रस्तुता पुराणे निर्माणमोहाजितसङ्गदोषाः आध्यात्मनित्या विनुवृत्तिकामाः द्वन्द्वैर्मुक्ता सुखदुःखसंज्ञै गच्छन्त्यमूढः पदमव्ययं तत् न तद्भासयते सूर्यः न शशङ्कानुपावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ट्यानि इन्द्रियाणि प्रकृतिस्थानि कर्ष्यति शरीरं यदवाप्नोति यच्चापुत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनुश्चायं विषयानुपसेवते उत्क्रमन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मनवस्थितं यतन्तोऽप्याकृतात्मानः नैनं पश्यन्ति चेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यश्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा उष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचामन्यं चतुर्विधं सर्वस्य चाहं हृदि संविशिष्टो मतस्मृतिज्ञानमपोहनं च वेदैश्च सर्वारहमेव वेद्यः वेदान्तकृद्वेदविदेह चाहं द्वाविमौ पुरुषो लोके क्षरक्षाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमं पुरुषस्वन्यः परमात्मेत्युहावृतः यो लोकत्रयमाविश्य विभक्तव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेवमसम्मूढः जानाति पुरुषोत्तमं स सर्वविद् मा सर्वभावेन भारतः इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ओम तत्सत् श्रीमद्भगवद्गीतासु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम प्राप्ति योगो नाम पंचदशोऽध्यायः। हरे कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे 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 राम कृष्ण हरे कृष्ण हरे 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 राम हरे राम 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 हरे कृष्ण।
हरे कृष्ण। Hare Krishna, you can start. अथ षोडशोऽध्यायः। श्री भगवान् उवाच अभयं सत्त्वसंशुद्धि ध्यानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसां सत्यं क्रोधः त्यागः शान्तिरपैशुनम् दया भूतेशवलोलुप्तं माधवं ह्रीरचापलम् तेजः क्षमा धृति शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारता दम्भो दर्पो अभिमानश्च क्रोध पारुष्यमेव च अज्ञानं च अभिजातस्य पार्थ सम्पदाम् आसुरीम् दैवी सम्पद्विमोक्षाय निबन्धाय आसुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डवा वो भूतसर्गो लोकेऽस्मिन् दैवः आसुर एव च दैवो विस्तर्शः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि च आचारो न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्पर सम्भूतं किमन्यात् कामहैतुकम् एतां दृष्टिवष्टाभ्यः नष्टात्मनो अल्पबुद्धयः प्रभवन्त्य उग्रकर्माणः क्षयाय जगतो हिताः कामामाश्रित दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहन् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयां च प्रलयान्तमुपाश्रिताः कामोपभोगपरमाः एतावदति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः इहन्ते कामभोगार्थम् अन्यायेन अर्थसञ्चयान् इदम् अद्य मया लब्धम् इमं प्राप्यसे मनोरथम् इदम् अस्तम् अदमपि मे भविष्यति पुनर्धनम् असो मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरो अहम् भोगी सिद्धो अहं बलवान् सुखी आढ्यो अभिजानवान् अस्मि को अन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्ये इति अज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धः धनमानमदान्विताः यजन्ते नाम यज्ञस्ते दम्भे नाम अविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः माम आत्मपरदेहेषु प्रविश्वन्तो अभ्यसूयकाः तानहं विशदा क्रूरान् संसारेषु नराधमान् क्षिपाम्य अजस्रं शुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि माम प्राप्येव कौन्तेय ततः यान्ति अधमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशन आत्मनः कामः क्रोधः तथा लोभः तस्मात् एतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारे स्त्रीभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिं यः शास्त्रविधिम् उत्सृज्य वर्तते कामकारतः न स सिद्धिं वाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुम् इह अर्हसि। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे दैव आसुर संपत्ति विभाग योगो नाम षोडशोऽध्यायः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण हरे कृष्ण हरे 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 राम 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 हरे हरे कृष्ण हरे कृष्ण Yes, Hemalata, yes, please unmute. हरे कृष्ण माता जी।
Hare Krishna. Hare Krishna. You can start. Om Sri Paramatmane Namaha. Atha Shraddhatraya Vibhaga Yogo Nama Saptadeshodhyayaha. Arjuna Uvacha Ye Shastra Vidhi Musrijya Yajante Shraddhayanvitaha Tesham Nishtha Ka Krishna Sattwamaho Rajastamaha. Sri Bhagavanu Vacha Trividha Bhavati Shraddha Dehinam Sa Swabhavaja Satviki Rajasi Chaiva Tamasi Cheditam Shrunu Sattvanurupa Sarvasya Shraddha Bhavati Bharata Shraddha Mayoyam Purusho Yo Yat Shraddha Sa Eva Saha Yajande Satvika Devan Yaksharaksham Rajasaha Predan Bhudaganam Schanye Yajande Tamasa Janaha Ashastra Vihidam Khoram Tapyande Etapojanaha Dambha Hangara Samyuktaha Kamaraga Belanvitaha Karshayandas Sharirastam Bhudagramamachedasah Mam Chaivandas Sharirastam Tan Vidhyasura Nischayan Aharastvabi Sarvasya Trividho Bhavadi Priyaha Yajnastabastadhadanam Tesham Bhedamimam Srunu Ayus Sattva Belarogya Sukha Pridi Vivardhanaha Tasya Sniktha Hridya Ahara Satvika Priyaha Kadvam Lalavanathyushna Tishna Ruksha Vidahinaha Ahara Rajasasveshta Dukkha Shogamaya Pradaha Yadayamam Gadarasam Pudi Paryushitam Chayat Uchishtam Abhichamethyam Bhojanam Tamasa Priyam Abhala Kankshibhir Yajno Vidhidishtoya Ijyate Yashtavyam Me Vedi Manaha Samadhaya Sa Satvigaha Abhisandayatu Bhalam Dembhartam Api Chaivayat Ijyate Bharata Sreshtam Tam Yajnam Vidhi Rajasam Vidhinam Asrishtanam Mandrahinam Adakshinam Shraddha Virahidam Yajnam Tamasam Parichakshade Devadvija Guru Prajna Pujanam Shaujamarjavam Brahmacharyam Ahimsa Cha Shariram Tapa Uchyate Anudvegakaram Vakyam Satyam Priyahidam Chayat Swadhyayabhyasanam Chaiva Vangmayam Tapa Uchyate Manak Prasada Saumyatvam Maunamatma Vinigraha Bhavasam Shuddhirityetat Tapo Manasam Uchyate Shraddhaya Paraya Taptam Tabastatrividham Nareihi Abhala Kankshibhir Yuktaihi Satvikam Parichakshate Satkaramana Pujartham Tapodembhena Chaivayat Kriyate Tadiha Proktam Rajasam Chalamadruvam Muthagrahanetmanyo Yat Pidhaya Kriyate Tabaha Parasyo Sadhanartham Va Tattamassamudahridam Dadavyam Midiyathanam Diyate Upakarine Teshe Kale Cha Patre Cha Tadhanam Satvikam Smritam Yattu Pratyupakarartham Phalam Uddishya Va Punaha Diyate Cha Pariklishtam Tadhanam Raja Samspritam Adesha Kale Yadhanam Apatrebhyascha Diyate Asatkritam Avajnadam Tattamasam Udahritam Om Tat Sadidi Nirdesho Brahmanastri Vidasmridaha Brahmanastana Vedascha Yajnascha Vihidah Pura Tasmado Mityudahritya Yajnadana Tabakriyaha Pravartande Vidhanoktaha
सततं ब्रह्मवादिनां तदित्यन्नभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दपार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुदं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रय विभागयोगो नाम सप्तदशोऽध्यायः। हरे कृष्ण हरे कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे राम हरे राम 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 हरे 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 कृष्ण हरे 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 राम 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 हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण Sabita Tiaji, please raise your hand. I am not able to find you. So are you going to recite 18th chapter, right? You are going to recite. Sabita, Mrs. Sabita, okay. Yes, please unmute. Yes, you can. अष्टादशोऽध्यायः मोक्षसन्न्यासयोगो नाम। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपःकर्म न त्याज्यमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपःकर्म न त्याज्यं कार्यमेव तत्। यज्ञो दानं तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मदमुत्तमम्। नियतस्तु तु सन्न्यास कर्मणो नोपपद्यते मोहात् तस्य परित्याग तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागबलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मदः। न द्वेष्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न हि देहभृधा शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यस्याभिनां प्रेत्य न तु सन्न्यासिनां क्वचित्। पञ्चैदानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम्। शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्रैवं सदि कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः।
यस्य नाहं कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमां लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रह ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदः प्रोच्यते गुणसंज्ञाने यथा वच्छृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम् यत्तु कृष्णवते तस्मिन् कार्ये सक्तमहैतुकम् अतत्त्वार्थवदत्वं च तत्तामसमुदाहृदम् नियतं सङ्गरहितम् अरागद्वेषदकृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसा अनवेक्ष च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्घो नहं वादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सुर्लुब्धो हिंसात्मको शुचिः हर्षशोगान्वितः कर्ता राजसः परिकीर्तितः अयुक्तप्राकृतस्तब्ध षडो नैष्कृतिको लसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्यकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च अयथावत् प्रजानाति बुद्धि सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसा वृता सर्वार्थान् विपरीतांश्च बुद्धि सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया दुधर्मकामार्थान् धृत्या धारयतेऽर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यास्रारमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिवं परिणामे अमृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगात् यत्तदग्रे अमृतोपमं परिणामे विषमिवं तत्सुखं राजसंस्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतं न ततस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियविशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तपः शौचं क्षान्तिराजवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषिगौरक्ष्य वाणिज्यं वैश्यकर्म स्वभावजं
परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् स्वे स्वे कर्मण्यभिरत संसिद्धिं लभते नरः स्वकर्मनिरत सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं तदं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुण परधर्मा सुनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सतोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धिः सर्वत्र जिदात्मा विगतस्पृह नैष्कर्म्य सिद्धिं परमं सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो हृद्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषौ व्युतस्य च विविक्तसेवी लघ्वासी यतवाक्कायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षति सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावान् यच्छास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशदे तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् करिष्यसि अथ चेत्त्वमहङ्कार न श्रोष्यसि न विनक्ष्यसि यदहङ्कारमाश्रित्य न उल्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धः स्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्यवशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद् गुह्यतरं मया विमृत्यैत्यदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न चाश्रुषवे वाच्यं न च मां योऽभ्यसूयति य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैष्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता मे तस्मात् अन्यप्रियतरो भुवि अध्येष्यते च इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभां लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतत्सुदं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोह प्रणष्टस्ते धनञ्जय अर्जुन उवाच
नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युता स्थितोऽस्मि गतसन्देह करिष्ये वचनं तव। सञ्जयोवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रौषम् अद्भुतं रोमहर्षणम् व्यासप्रसादात् श्रुतव एतद्गुह्यमहं परम् योगं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयं राजन् संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयो पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य ब्रूतमभ्युद्गतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवानीतिर्मतिर्मम। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। हरे कृष्णा। Hare Krishna, Hare Hare Krishna. Krishna, Krishna Krishna, हरे Krishna कृष्णा Krishna, Krishna Hare Hare, Hare Rama, Rama Hare Rama, Krishna Hare Krishna, Krishna Krishna Hare Hare, Hare Ram, Ram Ram Ram, Ram Ram, Hare Hare. Rama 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 Hare Hare. Hare Krishna, requesting everyone to stay in the meeting. There is an announcement. Thank you so much, all the dear devotees, for joining with us in this recitation program. Thanks to all the reciters for their wonderful chanting. Yes, so we are going to start the temple construction from next month on 22nd August. On the auspicious day of Balram Jayanti, we are doing Bhumi Puja. So those means we need all of your wholehearted contribution. So using your Lakshmi to Narayana Seva is the best way to purify your income also. So requesting everyone, according to your capacity, you can donate to the temple for this divine cause. So this is the best charity of all charities. That to today is very, very auspicious Ashada Ekadashi. Those who wants to donate can leave their number on the chat box. I will send them the message. Also, I'm leaving my WhatsApp number on the chat box, so you can also message me. Those who wants to donate. So there are lots of different sevas are there: brick seva and square foot seva, and also life member sevas, dharmakarta sevas. You know the benefits of life members. So it's like a lifetime investment. So accommodation for 3 days you will get in any ISKCON of the worldwide, and worth of 6,000 rupees books, Srimad Bhagavatam and other books you will receive as gift. And so these benefits are there. I'm going to send this the PDF. You can contact your teachers also. And also there are many different sevas. For life member is the amount is 35,555, and other sevas are there like Dharmakarta Seva and Dharmadhikari Seva, Mukhya Dharmadhikari Seva. You can do any seva according to your capacity. Yes, you can leave your number on the chat box. I'm going to send you the SMS with the links and with all the details with this PDF I'm going to send you. Yes, thank you so much everyone for your cooperation and support. Many of means you have donated already. Those who wants to donate, they can leave your number on the chat box. Thank you so much. Hare Krishna.
Yes. Yes. Many have sent your number in the chat box. I'm going to note these numbers, and I'm going to send the PDF and the details of the donation and the link also. Thank you so much. Hare Krishna. And also this is my number. If anyone wants to contact me, you can contact me. And the next Ekadashi is on 4th August. Hare Krishna. Thank you so much. Thanks once again for joining with us on this auspicious day of Ekadashi. Hare Krishna. Yes, let us all chant together Hare Krishna Maha Mantra 3 times. Yes. Hare Krishna, Hare Krishna, Hare Krishna, Hare Hare, Rama Hare Rama, Rama Rama Hare Hare, Hare Krishna, Hare Krishna, Krishna Hare Krishna, Hare Hare, Ram Hare Hare Krishna, Hare Hare Hare, Rama, Rama Hare Hare Hare, Hare, Hare Ram, Hare Hare Hare, Ram, Hare Ram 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 Hare. Rama, Hare Hare Rama, Rama, Rama Rama, Hare श्रीमद् भगवद गीता ग्रंथ राज की जय, श्रील प्रभुपाद की जय, श्रील गुरुदेव की जय, अनंत कोटि वैष्णव की जय, जय गौर प्रेमानंद। Yes, thank you so much. Many of you have given your number in the chat box. I'm going to send the link and the details of the donations. Thank you so much. Hare Krishna. Yes, Kumud D. Saptarshi.